प्रिय प्रेक्षकाः नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भूतपूर्वप्रधानमन्त्रिणः श्री जवाहरलाल नेहरू महोदयस्य औद्योगिकवसतिः विक्रेतुं निश्चिताय 48-19-वर्षे तीन्मूर्तिभवने नवे वासस्थाने प्रतिगमनात् पूर्वं स्वयम् अस्मिन् एव भवने उषितवान् आसीत्। दिल्लीदेशे ताज्मान् सिंह होटेल् समुच्चयस्य विपरीतदिशायां 3.7 एकर् भूमौ 24,000 पादे एव भवनस्य स्थितिः। ब्रिटिश् वास्तुशिल्पिः एड्विन् लूटियस् महोदयस्य 18 वर्षस्य श्रमाद् एव अस्य रूपकल्पनाम् अकरोत्। पूर्वं वसति विक्रयार्थं भवनस्वामिनौ 400 कोटी रूप्यकाणि एव चोदितवन्तौ आस्ताम्। राजस्थान राज्य राजकुमार्योः कुक्करी बनिदेवी नाम्नोः एव भवनं। प्रमुख भारत मध्य वणिक् एव भवनं क्रेतुम् अग्रिमे भवति। धन्यवादः।